श्रीगुरुभ्यो नमः। आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। करोतु मम कल्याणं हरिर्हयमुखाविदः गुरुश्च मध्वनामा मे वरदोस्तु निरन्तरं। श्रीगुरुभ्यो नमः। तत्कारित्वादहेतुः इति अस्मिन् विषये सूत्रभाष्यानुसारेण किंचित् अत्र प्रस्तूयते। सूत्रत्रयात्मकम् इदं प्रकरणम्। ईश्वरः कारणं कीदृशञ्च कारणं भवति, कीदृशश्च कारणं भवति, एवं तस्य कारणत्व उक्तौ आत्मनः यथा कारणत्वं न भग्नं स्यात् तथा अत्र व्यवस्थाप्यते समर्थ्यते च अस्मिन् प्रकरणे। पूर्वस्मिन् प्रकरणे कार्यमात्रं प्रति अभावः कारणम् इति खण्डयित्वा अस्मिन् इदम् अंशं खण्डयित्वा अस्मिन् प्रकरणे ईश्वरस्य कारणत्वं तत्रापि सूत्रत्रयम् अस्ति। प्रथमसूत्रम् एवम् अस्ति, ईश्वरः कारणं पुरुषकर्म आफल्यदर्शनात् इति। द्वितीयं सूत्रं पूर्वोक्तं न पुरुषकर्माभावे फल अनिष्पत्तेः इति। तृतीयं सूत्रं तत्कारित्वाद् अहेतुः इति। प्रथमसूत्राक्षरः एवं तात्पर्यञ्च ईश्वरः कारणं पुरुषकर्म आफल्यदर्शनात्। आफल्यं फलं न विद्यते अस्य इति अफलं, तस्य भावः आफल्यं तस्य दर्शनात् इति। अयं हेतुः ईश्वरः कारणम् इति सामान्याकारेण प्रतिज्ञा कृता। अत्र एवं यदि सामानाधिकरण्याय साध्य हेतोः सामानाधिकरण्याय यदि उच्यते तर्हि कार्यमात्रम् ईश्वरकारणकं फलोत्पत्त्यनुकूल ईश्वरेच्छां विना अन्य फल आफल्य दर्शनात्, अन्य कर्म आफल्य दर्शनात् इति आगतं। कार्यमात्रे कार्यमात्रं पक्षः, हेतुः ईश्वरकारणकम् इति। साध्यम् ईश्वरकारणकम् इति, साध्यम् ईश्वरकारणकत्वम् इति। हेतुः फलोत्पत्त्यनुकूल ईश्वरेच्छां विना अन्य कर्मणाम् आफल्य दर्शनादिति अस्ति व्याख्याने। एवं यदि उच्यते चेत् फलाभावात् इति स्वीक्रियते। अन्यकर्मणां नैयत्येन फलाभावात्। एवं फलाभावः श्रूयतां, कार्यमात्रम् अन्यकर्म निरूपित फलाभावः कार्यमात्रे अस्ति नैयत्येन। सर्वकार्यमित्यर्थः। सर्वकार्यं कार्यत्वेन कार्यमिति स्वीक्रियताम्। सर्वम् इति मास्तु, सामान्येन मास्तु, कार्यत्वेन कार्यं फल एवं एवं इति सिद्धेः इदं सिद्ध्यति इति। अतः तत्यक्तं फलाभावदर्शनादिति सूत्रे अस्ति। सूत्रे फलाभावदर्शनादिति सूत्रे अस्ति।
दर्शनादिति प्रमाणप्रदर्शनं प्रत्यक्षप्रमाणद प्रदर्शनं हेतुस्तु फलाभावादिति खलु तदेव विना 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 कर्तारं फलं तु न फलाभावः अनुत्पत्तिः एक एव तत्र इदं तु प्रसिद्धमेव फलोत्पत्त्याभावः फलाभावः एक एव खलु अत्र तु महेश्वर अत्र तु किं विचारः नास्ति इति भाति मम यतः दर्शनादिति तु प्रमाणप्रदर्शनं वेदान्तसूत्रेषु सर्वत्र दर्शनादिति भवति न हेतुदर्शनादिति मीमांसायामपि अस्ति यद् तावदेव अल एवं कर्तुं शक्यते वा इति चिन्त्यते कार्यं मास्तु व्याख्याने सुदर्शनाचार्य व्याख्याने एवम् अस्ति सुदर्शनाचार्य व्याख्यानं नवीन व्याख्यानं तत् खलु व्याख्याने तु एवम् अस्ति स्वीक्रियते वा न स्वीक्रियते अस्तु नाम अस्माकम् अर्थज्ञानार्थं नवीनव्याख्यानं दृश्यते चेदपि सभायां नवीनव्याख्यानं प्रमाणत्वेन न भवति तत्र एवम् उपात्तमिति सभायाम् उक्तं सर्वं प्रमाणं न इति अस्माभिः ज्ञायते सभायां किमुच्यते सभायाम् उक्तं प्रमाणमेव इति न स्वीक्रियते इति ज्ञातम् इति तथा न मया भवद्भिः जोक् क्रियते जोक् नास्ति सर्वैरपि ज्ञात्वैव उच्यते तत्र दोषाः भवेयुः तत्र नाम अस्तु अनुत्पत्तिरपि कार्यमात्रे कथम् उत्पन्नं खलु कार्यम् उत्पन्नं खलु ओ अत्र अल सूत्रे ईश्वरः कारणमिति अस्ति यदि ईश्वरं पक्षीकृत्य कारणत्वं साध्यते यथा नवीनग्रन्थेषु अस्ति ईश्वरः कारणं पुरुषकर्म आफल्यदर्शनादि इत्यस्ति किल तत्र तद्रीत्या उच्यतां सर्वाणि कर्माणि अफलानि स्युः इति प्रसङ्गः कस्यचित् कर्तुः अफलत्वदर्शनात् तदेव तदेव अफलत्वापत्तिः प्रसङ्गः यत्र अस्ति तत्रापि फलं यदि नोत्पद्यते तत्र आफल्यदर्शनम् उच्यते आफल्यम् उच्यते भो तत्तु प्रमाणप्रदर्शनं क्षित्यादिकं सकर्तृ कार्यत्वात् इति वदेव अत्रापि यथा कर्तारं विना तु अफलत्वं तु दृश्यते अतः ईश्वरः कारणं भवति इति अस्मिन् सूत्रे कर्तारं विना तत्र दृश्यते इति कार्यमात्रं तर्हि सर्वमपि कार्यम् ईश्वरकारणकमिति न सिद्ध्येत् क्वचित् यत्र फलं न भवति इदं सत्यं कर्तृघटितः कर्तृविशेषघटितः वस्तुतः प्राचीनग्रन्थेषु महीधरादिकमेव पक्षः नवीनग्रन्थे तु जन्यसामान्यं पक्षः येषु तु संशयः नास्ति तत्र तु पक्षत्वं नापेक्षितमेव परन्तु अस्माभिः इदं दत्तमस्ति किल शीर्षकं तात्पर्यटीकानुसारेण इति दत्तमिति भाति अत्रैव वयं विचारं कुर्मः एवं वा मया तु न ज्ञातं भाष्यानुसारेणैव चिन्तितं मया दोषः नास्ति भाष्यमेव उच्यताम् ईश्वरः कारणं पुरुषकर्माफल्यदर्शनात् इति यदि उक्तं तन्न कर्माभावे पुरुषकर्माभावे फल अनिष्पत्तेः इति द्वितीयं सूत्रम् एवञ्च प्रथमसूत्रे इदमुक्तं तात्पर्यतः यत्र फलार्थं प्रवृत्तः कर्म करोति क्वचित् फलं तस्य न प्राप्नोति तदा इदं सिद्ध्यति अस्य अनेन अस्य इदं कारणं न कारणं आत्मकर्म न कारणम् इति अस्य फलस्य आत्मकर्म न कारणम् इति सिद्ध्यति एवञ्च ईश्वरस्य कारणत्वं सिद्ध्यति इति प्रथमसूत्रस्य तात्पर्यं
द्वितीयसूत्रे प्रथमसूत्र एवञ्च किमायातम् इति चेत् अन्वयव्यभिचारः प्रदर्शितः यत्र यत्र कर्म तत्र तत्र फलम् इत्यस्मिन् अंशे अन्वयव्यभिचारः द्वितीयसूत्रे व्यतिरेकव्याप्तिमुखेन कर्मणः फलं प्रति कारणत्वम् उच्यते द्वितीयसूत्रमेवमस्ति पूर्वोक्तं न पुरुषकर्माभावे फल अनिष्पत्तेः यदि पुरुषकर्म न करोति यदि ईश्वरः एव कारणं पुरुषश्च न कारणं तर्हि कर्माभावे फलं क्वचित् दृश्येत न दृश्यते अतः पुरुषकर्म एव कारणं व्यतिरेकः इदानीं व्यतिरेकव्याप्तिः उक्ता भवति किमिति यत्र यत्र कर्माभावः तत्र तत्र फलाभावः यत्र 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 पुरुषकर्माभावः तत्र तत्र फलाभावः इति व्यतिरेकव्याप्त्या पुरुषकर्मणः फलं प्रति कारणत्वं सिद्ध्यति इति इदानीं अन्वयव्यभिचारेण कारणत्वाभावः व्यतिरेकव्याप्त्या कारणत्वम् इति प्रसंगे अंतिमसूत्रं तत्कारित्वाद् अहेतुः तत्कारित्वाद् अहेतुः इति अर्थः कर्मफलस्य ईश्वरकारितत्वात् एवञ्च ईश्वरकारितत्वात् नाम ईश्वर अनुग्रहात् ईश्वर संपादितत्वात् पूर्वोक्तः फल अनिष्पत्तेः इति पुरुषकर्माभावे फल अनिष्पत्तेः इति अयं हेतुः अहेतुः नाम हेत्वाभासः एव तत्कारित्वम् अत्र ईश्वरकृत ईश्वरः ईश्वरः कारयति इति न फलं सम्पादयति कारयति इति न जीव आत्मकर्तृत्वे तत्र आत्मकर्तृककर्मणि तस्य प्रवेशः अत्र नोच्यते किन्तु फलदाने एव अत्र विवक्षा अस्ति एवञ्च यथा न्यायस्वामी नाम साधुस्वामी कर्मानुसारेण फलं ददाति तथा रागद्वेषादिरहितः ईश्वरः कर्मानुसारेण फलं ददाति एवञ्च पूर्वोक्त अन्वयव्यभिचारोपि अत्र स्वीकृतः द्वितीयसूत्रोक्त व्यतिरेकव्याप्तिरपि स्वीकृता जीवस्य इति मास्तु आत्मनश्च कर्तृत्वं यथा स्यात् ईश्वरस्य च कारणत्वं यथा स्यात् इदम् अत्र तृतीयसूत्रे व्यवस्थाप्यते तत्कारितत्वाद् अहेतुः इति अन्वयव्यभिचारेण ईश्वरस्य कारणत्वं व्यतिरेकव्याप्त्या जीवस्य आत्मनश्च कारणत्वं फलं प्रति तत्कारितत्वाद् इत्यनेन तत्कारितत्वाद् इत्यत्र तत्शब्दार्थकः तेन अन्वयव्यभिचारवारणं भवति इति वक्तव्यं तत्शब्दार्थः ईश्वरः पूर्वं कर्मफलस्य ईश्वरकारितत्वात् इति सूत्राक्षरार्थः अहेतुः पूर्वोक्त द्वितीय सूत्रस्थ हेतुः अहेतुः इति शब्दार्थः एवञ्च ईश्वरस्य इदानीं कीदृश स्वभावः कुतः एवं न्यायस्वामी भवति कुतश्च एतादृश कर्मानुसारेण तस्य फलदातृत्वं नाम कीदृश स्वभाववत्वात् ईश्वरे तत्र फलशब्देन कार्यं स्वीक्रियते कर्म कार्यं जनयति वा पूर्वपक्षी तु कर्मशब्देन पुरुषकर्म स्वीकरोति तच्च पुण्यपापरूपं कर्म क्रियारूपकर्म तेन तु पुण्यपापे भवतः तेन तावत् फलं भवति इति
तावदैव पूर्वपक्षः सिद्धान्ती तु वदति अनेन न भवति ईश्वरेणैव भवति एवञ्च क्षित्यादिकं सकर्तृकम् इत्यस्ति किल तत्रैव पर्यवस्यति इदं सत्यं सत्यम् एवञ्च पर्यवसिततया ईश्वरसिद्धिरेव अत्र विवक्षितं परन्तु ईश्वरसिद्धिः इति तु भाष्ये न स्वीक्रियते किन्तु ईश्वरगुणसिद्धिः स्वीक्रियते ईश्वर नित्यज्ञान इच्छादि गुणवत्वं कीदृशं भवति इत्यादिकम् अत्र भाष्ये आलोच्यते ज्ञानेच्छा कृतयः एवञ्च तेनैव सत्यम् एवं क्ले अत्र ईश्वरस्य एतादृशस्वभावः इत्यत्र योगसूत्रमपि अत्र अस्ति क्लेशकर्म विपाक आशयैः अपरामृष्टः पुरुषविशेषः ईश्वरः इति तत्रैव एतादृश क्लेश कर्म विपाक आशयैः अपरामृष्टः ज्ञानादिगुणसम्पन्नः ईश्वरः एवञ्च ज्ञानादिगुणसम्पत्त्या तस्य आत्मत्वमपि सिद्ध्यति ईश्वरस्य एवं आत्मत्वोक्तौ अन्यगुणाः नाम अधर्मादिगुणाः अपि भवेयुः वा इति चिन्तायां भाष्ये उदाहृतं नोदाहृतं पर भाष्ये नास्ति व्याख्याने परन्तु समानार्थकशब्दः मूले भाष्ये अस्ति किमिति चेत् धर्मज्ञा उच्यते अधर्म अज्ञान अधर्म प्रमादरहित धर्मज्ञान समाधि विशिष्टः आत्मा इति सिद्ध्यति एवञ्च राहित्यम् अत्र योगसूत्रेण उक्तम् अपरामृष्टः आत्मा इत्युक्तौ राहित्यं तत्र योगशास्त्रे यावदहं जाने योगशास्त्रं मयापि न ज्ञातं योगशास्त्रे क्लेशकर्म विपाकाशैः अपरामृष्टः इत्युच्यते किल तत्र ईश्वरः निर्माणकायं कायं कञ्चन अधिष्ठाय करोति नैयायिकः तथा निर्माणकायं न स्वीकरोति वास्तविकतया एकैचित् स्वीकुर्वन्तु नाम निर्माणकायः एतेषां अस्पष्टम् अभूत् निर्माणकायः इत्युक्तौ शरीरं स्वीकृत्य सर्जनम् इति तावत् सांख्यैः स्वीक्रियते योगशास्त्रे स्वीक्रियते ओके नैयायिकमते तु शरीरं नास्ति किल भगवतः अशरीरित्वात् एवं न मया किमर्थमत्र प्रसन्नपदव्याख्यानविषये मया मम अभिप्रायं वदामि यदा भवतां मनसि क्लेशः भवति कदाचित् क्लेशः कोऽपि नास्ति एतादृशव्याख्यानं मया बहु दृष्टमस्ति अत्र प्रसन्नपद शास्त्रदीपिका तर्कपादस्य व्याख्यानम् एवं तत्र व्युत्पत्तिवादस्य व्याख्यानम् एतेषां एतत् तु महान्तः पण्डिताः बहुत्र उपकुर्वन्ति च सुदर्शनाचार्यः वा एवं परन्तु रेकार्ड् मध्ये वदामि परन्तु तत्र तेषां दोषाः अपि भवन्ति तत्तु दोषः अनवधानेन भवेयुर्नाम अनवधानेन यावान् अर्थ उदपाने इति न्यायेन अस्माभिः ते अंशाः स्वीकृत यतः न्यायभाष्यस्य व्याख्यानमस्ति अनन्तरं साङ्ख्यस्य व्याख्यानमस्ति न जाने व्युत्पत्तिवादस्य परामर्शे वेपतु सुब्रह्मण्यशास्त्रिभिः इति आदर्शः इति तथा कृतम् अस्ति तदनन्तरं मया सर्वं पठितं तदपि वदामि मम पठनकाले आदर्शव्याख्यानेन सह एव पठितमासीत् लकारार्थविवरणं तस्मिन् व्याख्याने इति आदर्शः इति वयम् अस्माकं गुरवः पृष्ठः तैरुक्तं तत्र एतेषां स्खालित्यम् अस्त्येव परन्तु महतां विषयेन अपराध्येम तत्र किमर्थं स्खालित्यम् अस्ति अस्माभिः वक्तव्यं परन्तु यावान् अर्थः इति न्यायेन अस्माभिः स्वीकर्तव्यम् अत एव प्रायः अस्माकमेव निर्णयः वर्तते नवीनग्रन्थाः तावत् प्रमाणत्वेन न उदाहर्तव्याः व्युत्पत्तिवादस्य बहूनि व्याख्यानानि सन्ति
वेणीमाधवशास्त्रिणां व्याख्यानम् अस्ति तत्रापि असम्प्रतिपत्तिरस्ति तत्र गूढार्थतत्त्वालोकः अनन्तरं शिवदत्तमिश्र नास्ति लक्ष्मीनाथ झा प्रकाशव्याख्यानं यद् उभयं तु बहुकालं पर्यन्तं प्रामाणिकमासीत् अस्मद्गुरूणां व्याख्यानं प्रमाणतरमेव तत्र विश्यते अस्तु एवञ्च इदानीं आगच्छन्तु धर्म तत्र प्रयत्नवदधिष्ठेयत्वम् एव यदि शरीरत्वम् अभिमतं तत् स्वीकुर्मः तदेव तत्र उक्तमस्ति अत्र मुक्तावल्या अधर्म मिथ्याज्ञान प्रमादरहितत्व कोऽपि गच्छति रहितः धर्मज्ञान समाधिविशिष्टः आत्मा सिद्ध्यति इति अत्र एवं आत्मा एतादृश आत्मा अणिमादि अष्ट ऐश्वर्यवान् अपि भवति तत्र अणिमा गरिमा चैव महिमा लघिमा तथा प्राप्तिप्राकाम्यम् ईशित्वं वशित्वं चाष्टभूतयः इति तत्रैव जिज्ञासा भवति ऐश्वर्यम् उच्यते शरीराभावे कथम् ऐश्वर्यम् इति अपि च धर्मोपि उच्यते कर्माभावे कथं धर्मः इति क्रियाजन्यत्वाभावात् तस्य च ईश्वरस्य च क्रियाभावात् कथं धर्मादिकम् इति अत्र उत्तरमेवम् उक्तं संकल्पानुविधायि वदतु संकल्पः अस्ति भगवतः संकल्पानुविधायी धर्मः न तु क्रियाजन्यधर्मः ईश्वरस्य इति एवम् अणिमादि ऐश्वर्यमपि संकल्पानुविधायी ऐश्वर्यमिति तत्र मम तु जिज्ञासा इदानीमपि अस्ति संकल्पानुविधायी कर्म धर्मः इति अगृहीतं तत्र किं भवति संकल्प एकनिमेषं मम प्रश्नः पूर्णः न जातः अत्र धर्मशब्देन प्राकृत क्रियाजन्य अदृष्टादिकं यदि ईश्वरस्य उच्यते वा अथवा धर्मान्तरं वा अयम् ईश्वरीयधर्मः पङ्क्तिः कथम् अस्ति वदन्तु मूले वा भाष्ये एवमस्ति अणिमाद्यष्टविधम् ऐश्वर्यं इति काम तदनन्तरं संकल्प अनुविधायी च अस्य धर्मः प्रत्यात्मवृत्तीन् धर्माधर्म संचयान् पृथिव्यादीनि च भूतानि प्रवर्तयति इति धर्म संकल्प अनुविधायी धर्मः इत्यस्य व्याख्यानेपि न गृहीतः भगवतो धर्मः नास्ति धर्मो नाम अदृष्टं च अस्य धर्मः इत्यस्ति अस्य नाम अस्य तु एतन्निष्ठः इति अर्थः अस्य धर्मः नाम तन्निष्ठः इति अर्थः नास्ति यो धर्मः कश्चित् सम्बन्धस्तु वक्तव्यः अस्य इति तेन प्रवृत्त्यः अयं धर्मः तस्य अधिष्ठाता अयं भवति अदृष्टस्य धर्मस्य अयं भवति अधिष्ठाता किन्निष्ठः धर्मः इदानीम् आत्मनिष्ठः जीवनिष्ठः धर्मः तर्हि अधर्मोऽपि आत्मनिष्ठः नाम जीवनिष्ठः तर्हि अधर्म मिथ्याज्ञान प्रमादरहित धर्म ज्ञान समाधिविशिष्टः आत्मा इति विशिष्टोऽपि अत्र उक्तः धर्मः इति अस्य क्रियाजन्यधर्मः इत्येव स्वीक्रियताम् संकल्पानुविधायी च अस्य धर्मः इति कुतः दिनकर्यादिषु धर्मादिकं नास्ति इत्येव उक्तम् अस्य धर्मः प्रत्यात्मवृत्ति समीचीनम् अत्र धर्मो नाम अत्र वर्तमानः अस्य धर्मः नाम वर्तमानः कश्चन पदार्थः अधर्मविरुद्धः धर्मः एवं मिथ्याज्ञानविरुद्धं निष्ठा अല്ല तत्र प्राक् विशिष्टः इत्युक्तौ अत्र आचार्यः वदामि अधर्म मिथ्याज्ञान प्रमाद हान्या धर्म ज्ञान समाधि संपदा च विशिष्टम् आत्मान्तरम् धर्मज्ञान तत्र अस्ति धर्मज्ञानं
एवञ्च पूर्वोक्तविरुद्धस्वभावोऽपि उच्यते अधर्मशब्देन धर्मः एवं मिथ्याज्ञानशब्देन विरुद्धः ज्ञानं प्रमादशब्देन समाधिः विशिष्टम् आत्मान्तरम् ईश्वरः तस्य च धर्मसमाधिफलम् अणिमादि ऐश्वर्य एवञ्च अत्र क्रियाजन्यधर्मः इति न किन्तु सङ्कल्पानुविधायी धर्मः इत्युच्यते एवञ्च आचार्यः एवम् अत्र मया उपरि पङ्क्तिं पश्यामि तद् न तावदस्य बुद्धिं विना कश्चित् धर्मो लिङ्गभूतः शक्यः उपादयितुम् एवञ्च बुद्ध्यादिलिङ्गेनैव सः निर्णयः तस्य सिद्धिः बुद्ध्यादिलिङ्गेनैव भवति उपरि पङ्क्तिः दृश्यतां न तावत् अस्य बुद्धिं विना कश्चित् धर्मो लिङ्गभूतः शक्यः उपपादयितुम् इत्यस्ति तत्र तु धर्मः नास्ति इति उक्तमस्ति बुद्ध्यादि इत्यस्ति बुद्धिं विना बुद्धिस्तु अस्ति पूर्वोक्तं बुद्ध्यादिलिङ्गाद् ईश्वरः सिद्ध्यति पूर्वोक्तं तु तथैव अस्ति नास्ति इति मया नोच्यते अत्र मया तु एवं चिन्तितम् अत्र एवम् उच्यते चेत् मया तु एवं चिन्त्यते क्रियाजन्यधर्मः दिनकर्यादिषु निषिद्धम् अत्र तु स्वरूपभूतं स्वरूपभूतम् अस्तु स्वरूपभूतं मास्तु बहु भाष्यमेव पृच्छति वा ततः आगत्य भाष्यं पृच्छति एवञ्च क्रियाजन्यधर्मः अत्र निषिध्यते किन्तु सङ्कल्पानुविधायी धर्मः स्वीक्रियते अत्रैव प्रश्नः सङ्कल्पानुविधायी धर्मः इति कथं सूत्रं तत् कथं सूत्रं नाम संख्या वा 4120 4121 इति समापनीयं समापयन्तु एवञ्च ईश्वरधर्मः सङ्कल्पानुविधायी अपि च अणिमादि ऐश्वर्यं शरीराभावे कथं भवति कीदृशश्च भवति तदपि न ज्ञातं मया अणिमादि ऐश्वर्यं शरीराभावे अणिमा महिमा गरिमा इत्यादिकं तु यद्यपि फलं प्रापयति शरीरं तु नोक्तं यावदुक्तं एवञ्च यथा पिता अपत्यान् प्रति न्यायानुसारेण अपत्यानि प्रति न्यायानुसारेण फलं ददाति तथैव पितृरूपः ईश्वरः आप्तः भवति एवं न्यायानुसारेण फलं ददाति श्रूयताम् श्रूयताम् अत्र पूर्वत्र अभावस्य कारणत्वं खण्डितम् इदानीं अपरः श्रूयताम् अपरः आह इत्युक्तौ ईश्वरः कारणं पुरुषकर्म आफल्यदर्शनादि पूर्वपक्षप्रकरणे अपरः आह इत्युक्तम् अत्र तु तत्कारित्वाद् अहेतुः इति तु सिद्धान्त अभिप्रायः खलु एवम् आप्तश्च ईश्वरः इति सिद्ध्यति तदनन्तरं बुद्धिमत्कर्तृकत्वं प्रपञ्चस्य एवञ्च बुद्धिलिङ्गेन ईश्वरस्य सिद्धिः एवञ्च बुद्ध्यादिलिङ्गेन सिद्धस्य ईश्वरस्य प्रत्यक्ष अनुमान आगम विषयातीतः इति न कोऽपि वक्तुं शक्यते इति निरूपाख्य अथवा निर्विशेष ईश्वरस्य निर्विशेष ईश्वरः न भवितुमर्हति इत्यपि अस्मिन् प्रकरणे एव भाष्ये उल्लिखितः कृष्णार्पणमस्तु हरये नमः तत्र तात्पर्यटीकायां नन्वस्य कर्मानुष्ठानाभावात् कुतो धर्मः तथा च अणिमादिकम् ऐश्वर्यं कार्यरूपं विनैव कर्मणा इति
अकृताभ्यागम प्रसंग इत्यतः संकल्पान विधायी चास्य धर्मः इति प्रवर्तयतु किम एतावता इत्यतः एवंच स्वकृताभ्यागमस्य अलोपेन इति इदं वाक्यं तु वार्तिकस्थं वाक्यं यथा पिता अपत्यानाम् इति स्वकृताभ्यागमस्य अलोपेन इति भाष्ये यत् सिद्धं तस्य निराकरणं न कृतम् इत्येव अर्थः इति परन्तु धर्मशब्दार्थः वार्तिके कर्मजन्यस्य धर्मस्य अभावेपि किमपि धर्मपदवाच्यं किमपि अस्ति वक्तव्यम् अस्ति इति एव व्याख्यानं दृश्यते। तत्र पश्यन्तु माभूत् बाह्यानुष्ठानं संकल्पलक्षण अनुष्ठानजनितधर्मफलम् अस्य ऐश्वर्यं जगन्निर्माणफलमिति न अकृताभ्यागमप्रसंग इति इत्यर्थः। तदुपरि स्यादेतत् प्रयोजनं विना न प्रेक्षावतां प्रवृत्तिः इति अनन्तरं वदति। एवं भाति तत्र अनुवादकरणकाले ईश्वरस्य नित्यं मनः स्वीक्रियते इति कश्चन पक्षः। नित्यं मनः स्वीक्रियते, अतः शरीरं विनापि ईश्वरस्य मनस्संयोगः भवति, तेन संकल्पः भवति, तेन संकल्पेन सर्वमपि संकल्पः कादाचित् कः भवतु आत्ममनस्संयोगेन ईश्वरे संकल्पः भवति, तेन संकल्पेन ईश्वरे धर्मः लौकिक एतद्धर्मसदृश अलौकिकधर्मसदृशः अलौकिकान्तरधर्मः कश्चन धर्मः कश्चन भवति। धर्मः न धर्मो मास्तु, तत्र तत्कार्यहेतुत्वे कार्यहेतुभूतः अतिशयः, कार्यहेतुभूतः कश्चन अतिशयः भवति। तेन अतिशयेन शरीरादिकं विनैव अणिमादि अष्टैश्वर्यसिद्धिः इति उक्तमस्ति। परन्तु तदुपरि अणिमाद्य अष्ट ऐश्वर्यसिद्धिः नोक्ता, भाष्ये तु अस्ति, भाष्ये तु एवमस्ति, एतैः उक्तं टीकायां तु एतावदेव अस्ति। मनः इत्यंशः मया योजितः यतः ग्रन्थान्तरे वर्तते। तत्र शरीरं विना भगवतः कथं संकल्पः इति प्रश्नं विधाय तत्र तार्किकाः वदन्ति तत्र मनः स्वीक्रियते, मन एव हि संकल्पहेतुः इति वदन्ति। संकल्पः इच्छारूपः, इच्छाविशेषरूपः, नित्य इच्छा। प्रश्नः कः इति चेत् ईश्वरस्य ज्ञानेच्छाकृतयः स्वीक्रियन्ते नैयायिकैः, तत्तु तावत् लोकविलक्षणं वर्तते। शरीरादिकं विना इच्छादिकं ज्ञानादिकमपि नास्ति किल, ज्ञानादिकं नास्ति इति प्रश्ने तदानीं तैः उक्तमस्ति शरीरं नापेक्षितमस्ति, इच्छायाः कृते मनः अपेक्षितं। तत्र नित्य इच्छा नोच्यते, नित्य इच्छा नोच्यते, संकल्पः सृष्टिहेतुभूतसंकल्पः, सः संकल्पः अनित्यः इत्येव उच्यते। इच्छास्वरूपः भो सिसृक्षा वा तादृशी वा काचन इच्छा, तथा किञ्चित् मतम् अस्ति। तन्मतम् अहं प्रदर्शयामि। तत्र शरीरम् अपेक्षितं, अपेक्षितं तदेव अदृष्टम् अस्माभिरुच्यमान अदृष्टतुल्यं किञ्चित् क्रियाजन्यं नास्ति इति परन्तु वार्तिके किमपि नास्ति। तत्तु सिद्धान्ते एव तत्तु महद्दीर्घाधिकरणे उक्तं किल, न तत् जीवगत सत्यं भवद्भिरुक्तं समीचीनं। तत्र शुश्रूषायां जीवगत अदृष्टमादाय एव निर्णयः क्रियते। तत् विद्यमानपङ्क्तेः समन्वयार्थं प्रयत्नः क्रियते तावदेव। तत्र समयः अस्ति चेत् किञ्चित् वदामि। अत्र वक्तव्यांशः कः इति चेत् तात्पर्यटीकायां तत्र अद्भुतरीत्या प्रश्नानां समाधानम् उक्तमस्ति। मया तु न स्मर्यते, स्मृतं यावद् उच्यते। अत्र
किम् अत्र वेदान्तिनः मीमांसकः भाट्टमीमांसकः मया प्राभाकरमीमांसकैः उक्तं वा मया न ज्ञायते तत्र शास्त्रदीपिकायाम् उक्तमस्ति तत्र ईश्वरानुमानखण्डनं कृतं तस्य समाधानं टीकायां विद्यते तत्र न्याय अस्ति वा अस्ति समीचीनं प्रथमतः अस्तित्वसिद्धिः तदनन्तरं प्रधानकारणत्वसाङ्ख्यमतखण्डनं तद् वदामि अहं वदामि यतः बहु विस्तृतम् अस्ति संक्षिप्तरूपेण अहं वदामि तत्र प्रधानकारणत्ववादः वार्तिके एव खण्डितः अत्रापि टीकायाम् अपि विस्तरेण खण्डितः तदुपरि इतरैः वेदान्तिभिः शास्त्रदीपिकायामपि खण्डनं यत् कृतमस्ति विशेषविरोधः प्रसिद्धमस्ति विशेषविरोधः इत्युच्यते विशेषविरोधस्तु शरीरादिमद्भिन्नकर्तृकं शरीरादिमद्भिन्नकर्तृकत्वं न सेत्स्यति लोके तावद् शरीरादिमत्वेनैव कर्ता सिद्धः वर्तते अतः विशेषविरोधः इत्यस्य व्याख्यानं चेत् विशेषो नाम कर्तृविशेषः एवम् अत्र प्रकृतिकर्ता साध्यः साध्य विरोधशब्दस्य तदभावव्याप्यत्वमर्थः तत्र किं भवति भवता यादृशो विशेषः इष्टः तदभावव्याप्तिरेव दृष्टा इत्यादिकम् उक्तमस्ति नाम शरीरादिमद्भिन्नकर्तृकत्वव्याप्तिरेव दृष्टा शरीरादिमत्कर्तृकत्वव्याप्तिरेव दृष्टा नाम यद्यत् कर्तृ तत् शरीरी इत्येव दृष्टम् एवञ्च शरीरादिमद्भिन्नकर्तृकत्वम् इति यो विशेषः न सेत्स्यति इति प्रश्नः तत्र तथा सिद्ध्यतु पक्षधर्मताबलात् सिद्ध्यतु इतरबाधसहकारात् सिद्ध्यतु इति चेत् इतरबाधसहकारो नाम सिद्ध्यतः वह्नेः न तत्र पर्वतः वह्निमान् धूमाद् इति स्थले धूमेन वह्निः अनिमीयते तत्र पर्वतः महानसीयेतर वन्यभाववान् पर्वतः इतरबाधः नाम महानसीयवन्यभाववान् इति बुद्धिरस्ति चेत् भो मया गृहीतं वदामि भो भवान् भवता गृहीतं तु अन्यथा उच्यते अनन्तरं भवता उच्यतां भवता यद् अवगतं तद् भवता उच्यतां तत्र इतरबाधसहकारेण अथवा सिद्ध्यतः ज्ञानस्य नित्यत्वे लाघवं प्रकृते ज्ञानस्य इच्छायाश्च कृतेश्च नित्यत्वे एकत्वे लाघवमिति लाघवज्ञानवशात् भवति इत्यादिरीत्या उच्यते तत्र मुख्यः विषयः कः इति चेत् तथा चेत् तृणादीनां शास्त्रदीपिकायाम् अस्ति तृणादीनां तत्र रूपादिपरावृत्तिर्भवति हिमेन तर्हि हिमम् अग्निमत् इति स्थाप्यताम् हिमं सामानाधिकरण्यसम्बन्धेन अग्निमत् रूपादिपरावृत्तिं प्रति तदेव वेदान्तदेशिकैः मर्मरीभावः इत्युच्यते रूपादिपरावृत्तिः तृणादीनां मर्मरीभावं प्रति अग्निः कारणं परन्तु हिममेव अस्ति तत्र अतः हिमं सामानाधिकरण्यसम्बन्धेन अग्निमत् इति चिन्ता नास्ति बहु तर्हि अग्नौ शैत्यं पक्षधर्मताबलात् शैत्यं सिद्ध्यतु इति प्रश्नः क्रियते शीताग्निः सिद्ध्यतु पक्षधर्मताबलात् अतः कथं इतरबाधस्तु स्पष्टः अत्र हिमम् अस्ति हिमसहचरितः अयं वह्निः तत्र मर्मरीभावहेतुत्वं तावत् अग्नेः अस्ति अतः अत्र अग्निरस्ति अग्निर्नास्ति इति वक्तुं न शक्यते अग्निस्तु साधनीयः एव
औष्ण्यञ्च बाधितम् औष्ण्यं बाधज्ञानम् अस्ति शीताग्निः साध्यताम् इति प्रश्नः शैत्यं सिद्ध्यति शीताग्निः सिद्ध्यति उष्णस्य नहीं सामानाधिकरणं तु अग्नेः हिमस्य च तत्र नहीं तथा नास्ति नहीं हिमनिष्ठशैत्यं कथमित्युक्तौ औष्ण्याभावद् औष्ण्यं तु औष्ण्याभावः प्रत्यक्षसिद्धः औष्ण्यबाधज्ञानम् अस्ति औष्ण्यबाधज्ञानम् अस्ति न तद् औष्ण्याभावस्य न औष्ण्यं नास्ति चेत् साधयितुं शक्यते साक्षादेव अतः शैत्यं हिमनिष्ठम् अग्नौ कथं साध्यते सामान्यकरणं त्रयोः मया किम् उक्तं नहीं भवता किं गृहीतं मया किम् उक्तं हिमे सामानाधिकरण्यसम्बन्धेन मर्मरीभावहेतुत्वात् अग्निः साधनीयः साधनीये अग्नौ शैत्यं पक्षधर्मताबलात् आपाद्यते एवं तद्वत् इदानीं लोके रूपपरावृत्तिहेतुं प्रति उष्णत्वविशिष्टवह्नेरेव खलु कारणत्वं क्लुप्तं तन्नास्ति इति कृत्वा इदानीं उष्णत्व अभावविशिष्टवह्नेः साधनेन किं प्रयोजनं परं सत्यं परन्तु पक्षधर्मता अस्ति किल तत्र हिमे अत एव हिमम् आनीतं प्रकृते किम् उच्यते अत्र भवता यदि नित्यज्ञानं साध्यते तद् शरीरादिमद्भिन्नः कर्ता साध्यते तद् इदमपि साध्यताम् अतः किं भवति भवता किम् उक्तम् इतरबाधसहकारेण पक्षधर्मता बलादि इत्युक्तं वा इत्युक्तं किल अत्र किं भवति तस्य बाधकं किञ्चित् अस्ति किं बाधकं यदि कश्चित् पुरुषः तस्य वह्नित्वावच्छेदेन महानसीयत्वबुद्धिः अस्ति इति मन्यताम् महानसीयतरत्व अयं वह्निः महानसीयेतरः इति ज्ञाने सत्यपि महानसीयेतरवह्निः न सिद्धो भवति निश्चितं चेत् अतः तथा ज्ञानं भ्रमात्मकज्ञानं वा भवतु वह्नित्वावच्छेदेन महानसीयत् इदं सर्वं तु अन्यैः पृष्टम् एतैः किम् उच्यते टीकाकारैः सुलभं समाधानम् उक्तमस्ति पश्यतु अयं सर्वोपि प्रश्नः कुत्र भवति आत्ममनस्संयोगेन यत्र ज्ञानं भवति तत्र भवति वयम् आत्ममनस्संयोगः मया मध्ये यदुक्तमस्ति सङ्कल्पः मनः इत्यादिकं तत्सर्वं तु केनचित् मतान्तरेण उक्तमस्ति परमसिद्धान्ते किं भवति ईश्वरे आत्मनस्संयोगः नास्ति आत्मनस्संयोगादिकारणके ज्ञाने एतादृश आपत्तिः कर्तुं शक्यते एवं सत्यं सत्यम् एतैस्तु किम् उच्यते वह्नित्वावच्छिन्नं महानसीयत्ववत् इति निश्चयः तथा निश्चयः अत्र नास्ति इति वदन्ति कुतः नास्ति इत्युक्तौ कुतः नास्ति इति एते वदन्ति ज्ञानं तावत् तत्र अस्ति तत्र क्षित्यादीनां महीधरादीनां निर्माणहेतुभूतं ज्ञानं वा कृतिर्वा अस्ति तत्र प्रतिपत्तिर्नास्ति तस्य ज्ञानस्य नित्यत्वं वा नित्यत्वं त्यजतु आत्मनस्संयोगादि हेतुकत्वं तु एतावत्पर्यन्तं न सिद्धं ज्ञानम् इत्येव सिद्धमस्ति तथा न सिद्धं तथा तत्र भवतु तथैव भवतु अस्माकं ज्ञानेषु सर्वेष्वपि आत्मनस्संयोगादि हेतुकत्वं सिद्धं भवतु परन्तु इदम् अस्ति एकं ज्ञानम् अस्ति किल इदं ज्ञानम् इच्छाकृतिः तत्र कस्यापि प्रतिपत्तिर्नास्ति जगत्सृष्टिकारणीभूतं ज्ञानं कस्यचित् ज्ञानं भवेत्
तदपि आत्मनसंयोगजन्यं भवतु तस्य ज्ञानं जीवस्य ज्ञानमिति मन्यता केषां जीवस्य ज्ञानम् अस्मदादीनां मध्ये कस्यचित् उपचितपुण्यविशेषस्य ज्ञानमिति मन्यता तदपि न सिद्धम् इदानीं तद् ज्ञानं तु सिद्धं तद् ज्ञानं तु सामान्यव्याप्त्या यद्यत् सामान्यव्याप्तिरेव न सिद्धः भो यावत्पर्यन्तम् अस्य ज्ञानस्य तेषाम् अयम् अभिप्रायः अस्य ज्ञानस्य सकर्तृकमिति व्याप्तिस्तु वर्तते कार्यमात्रं सकर्तव्यमिति अस्ति नास्ति अतः ज्ञानसामान्यम् आत्मनस्संयोगजन्यम् इति तु निर्णयः नास्ति किल एतावत्पर्यन्तं विशेषावधारणं नास्ति ज्ञानसामान्यस्य खण्डनावसरे उच्यते तत् कुत्रापि तर्हि न स्यात् खलु अन्यसामान्यं महानसीयत्ववत् इत्यपि एतावधारणं कुत्रापि न स्यात् नास्ति तत्र अयं तु भ्रमः महानसीयत्व वह्नित्वावच्छेदेन महानसीयत्वनिश्चयस्तु भ्रमः अत्र तु भ्रमात्मकं भवतां तादृशज्ञानमस्य अस्माकं बाधकं नास्ति विषयपरिशोधनं क्रियते तद् पश्यतु इदानीं ज्ञानम् इच्छा कृतिश्च अपेक्षिताः इति अपेक्षिताः इत्यत्र विरोधः अपेक्षितानि वा नपुंसकम् अनपुंसकेन ज्ञानम् इच्छा कृतिश्च अपेक्षितानि परन्तु ज्ञानादीनि इमानि आत्मनस्संयोगे हेतुकानि इत्येव निर्बन्धः नास्ति तावत् न निश्चितम् अतः आत्मनस्संयोग अहेतुकं ज्ञानं नित्यमपि भवितुमर्हति शरीरादि अनधीनमपि भवितुमर्हति इति तत् पेपर् दीयताम् इदानीं भवतां साहाय्यम् अपेक्षितं तत्र अस्ति ಇಲ್ಲ ಪುಸ್ತಕ ಬೇಡ ಅದು ಟೀಕಾ ಬೇಡ ಟೀಕಾ अस्ति भो अत्र नास्ति वा तत्र इदम् अस्तु तर्हि पुस्तके कदाचित् स्यात् द्वितीयः तत्र रूपादिमत्वं अतः किं फलितमिति फलितं किमिति चेत् ज्ञानादिकं भवति चेत् कृतिः शरीरादिमद्भिन्ननिष्ठा इति नैयायिकः ब्रवीति ईश्वरकृतिरेव किल प्रकृता शरीरादिमद्भिन्ननिष्ठा इति वदति किल तत्र शरीरादिमद्वृत्तित्वमेवेति निर्बन्धः नास्ति यः तावत् आत्मनस्संयोगादिना जायते कृत्यादिः ज्ञानादिः तत्र शरीरादिकम् अपेक्षितम् अत्र तु नापेक्षितं अतएव अस्माभिः साध्यते पक्षधर्मताबलात् साध्यते न हि पक्षधर्मताबलात् साध्यमानं विरोधे सत्येव बाध्यते तृणादिमर्मरी भाव हेतुत्वादिति उच्यते किल तत्र विरोधः अस्ति तत्र हिमे तत्र मया समाधानम् उक्तमस्ति यतः ज्ञानं तावत् इदानीं महीधरादौ हेतुभूततया विद्यमान अस्माभिः उपादीयमानं ज्ञानं किं रूपमिति इदानीं न निश्चितम् एतावत्पर्यन्तं तदेव ज्ञान तत्तु परन्तु समीचीनं परिचितं दृष्ट्वैव निर्णीयते स्वीकरोमि परिचितं दृष्ट्वा क्षित्यङ्कुरादिषु कर्ता भवता ज्ञायते वा परिचित इदानीं लोके घटः निर्मीयते केनचित् तत्र कुलालः ज्ञातः तदा कुलालः दृष्टः कुविन्दः दृष्टः क्षित्यङ्कुरादिषु को वा दृष्टः दृष्टः किल एवं यदि अदृष्टकर्तृ ज्ञानम् एकमेव अस्तु यथा मनस्संयोग मनस्संयोगेन अजन्यमानं ज्ञानम् इति स्वीक्रियते एवं कृत्यादि विनापि किञ्चित् ज्ञानविशेषः तत्रापि आगच्छति जगज्जनयति ज्ञानमात्रम् इति कल्प्यते तदनन्तरं वस्तुमात्रम् इति कल्प्यते सत्यं सत्यं तद् वदामि
परिचितं न कल्पनीयं लोके ज्ञानवतामेव कर्तृत्वं दृष्टम् अत्र ईश्वरस्तु सिद्ध्यं ज्ञानशून्योऽपि कर्ता भवति इति कुतः वदामि समीचीनः प्रश्नः अयं प्रश्नः अन्यैः कृतः एव तस्यापि समाधानम् उच्यते प्रथमतः लोके कार्यत्वावच्छिन्नं प्रति कृतित्वावच्छिन्नं कारणं कार्यत्वावच्छिन्नं प्रति ज्ञानत्वावच्छिन्नं कारणं इच्छात्वावच्छिन्नं कारणम् इति तु कार्यकारणभावः क्लुप्तः महेश्वर किञ्चित् सावधानं शृणोतु वदामि भोः अहं वदामि न किञ्चित् शास्त्रीयं समाधानं मदीयं समाधानं न अतः श्रुत्वा अनन्तरं वदन्तु तत्र लोके ज्ञानत्वावच्छिन्नस्य कार्यत्वावच्छिन्नस्य तथा कृतित्वावच्छिन्नस्य कार्यत्वावच्छिन्नस्य च कार्यकारणभावस्तु क्लुप्तः तत् अपन्नोतुं न शक्यते किं तत्र किं भवद्भिः इदानीं पृच्छते यतैः पृष्टमस्ति तर्हि ज्ञानमेव अस्तु ज्ञानमेव अस्तु इच्छाकृती मास्तु मास्तां किञ्चित् श्रूयतां भो विलक्षणज्ञानमिति तदेव वदामि किं भो मम वाक्य अहं तु ग्रन्थात् वदामि भवन्तः पृच्छन्ति ग्रन्थवाक्यं किञ्चित् शृण्वन्तु ग्रन्थवाक्यं वदामि वदामि प्रश्नः कः एतदपेक्षया समीचीनप्रश्नः मया उच्यते ज्ञानं ज्ञानत्वावच्छिन्नस्य कार्यत्वावच्छिन्नस्य च कार्यकारणभावस्तु अस्त्येव नास्ति इति न अतः न तत्र भोः किञ्चित् शृणोतु इदम् अहं न जानामि वा किञ्चित् शृणोतु तत्र एतत् कार्यकारणभावस्तु सिद्धः एवं प्रश्नः कर्तुं शक्यते अत्र समीचीनः प्रश्नः भवद्भिः उच्यमानं ज्ञानं नित्यं नित्यस्य ज्ञानस्य स्वीकारे नित्य इच्छा किमर्थः जानाति इच्छति यतते अयं क्रमः लोके दृष्टः तर्हि नित्यज्ञानस्य नित्येच्छायाः नित्यकृतेश्च जन्यजनकभावः नास्ति किमर्थं स्वीक्रियते अयं प्रश्नः एवं भवति अतः ज्ञानमेव स्वीक्रियताम् अन्ततो गत्वा इति एकः प्रश्नः द्वितीयः प्रश्नः कर्तुं शक्यते ज्ञानम् इति मास्तु अन्यद् वस्तु किञ्चित् भवतु अथवा अन्यद् विलक्षणतया ईश्वर एव जनयतु इदं सर्वं नास्ति लोकसिद्धम् इदम् अनुमानं यदस्ति ईश्वरानुमानं लोकसिद्धं दृष्टान्तीकृत्य इदम् अनुमानं प्रवर्तते लोके तु ज्ञानत्वावच्छिन्नस्य कृतित्वावच्छिन्न इच्छात्वावच्छिन्नस्य कृतित्वावच्छिन्नस्य कार्यत्वावच्छिन्नं प्रति कारणत्वं तु क्लुप्तम् अतः ज्ञानं विना भवतु इच्छां विना भवतु इति प्रश्नः कर्तुं न शक्यते यद्यपि सिद्धान्तः स एव भवन्तः स्वीकुर्वन्ति सत्यं तथा नास्ति एवं सत्यं तदपि उदयनाचार्यैः उक्तमेव अस्ति पदात् खलु पदात् प्रत्ययतः वा कुत्रचित् समीचीनं मया प्रधान अनुमाने एव मया विचारः क्रियते ज्ञान एतेषां कार्यकारणभावः लोके सिद्धः अतः ज्ञानम् इच्छाकृतिश्च यद्यपि कार्यकारणभावानापन्नाः तथापि त्यक्तुं न शक्यन्ते तथा कार्यकारणभाव अनापन्नाः तथापि तेषु एकं भवतु द्वे भवेताम् इति प्रश्नः नास्ति परन्तु कुत्रापि कार्यकारणभावकाले इदानीम् आत्मनस्संयोगजन्ये इत्युक्तं किल एतादृशकार्यकारणभावस्तु लोके नास्ति न गृहीतः शरीरादिविशिष्ट आत्मनस्संयोगजन्य ज्ञानं कारणम् इति तु न वदामि भवतां प्रश्नम् अनुद्य वदामि शरीरादिकं विना यद् इन्द्रियाणि विना कुत्रापि ज्ञानं कारणं नास्ति सत्यं
सत्यं बुद्धिं प्रति आत्मनस्संयोगजन्य विशेषणज्ञानं कारणम् इति उच्यते वा? उच्यते वा? कारणतावच्छेदं भवतां प्रश्नः मया स्वीक्रियते, समाधानं तु प्रश्नस्तु स्वीकृतः, ग्रन्थकारैः किम् उत्तरं दीयते तद्द्रष्टव्यम् अस्माभिः। तैस्तु किम् उच्यते, लोके तावत् शरीरादिना क्रियमाणेषु वस्तुषु अयं कार्यकारणभावः तत्र दृष्टः। यद्विशेषयो कार्यकारणभावः सः असतिबाधके तत्सामान्ययोरपि अत्र तु बाधकम् अस्ति। यत्र क्षितिमहीधरादौ सावयवत्वेन कार्यत्वेन निश्चिते पदार्थे तत्र हेतुभूतः कर्ता न दृष्टः। अस्माभिस्तु किं क्रियते, ज्ञानादिकं तु कल्प्यते, ज्ञानादिकं विना इदं न भवति इति। अतः तावता तु शरीरादिकं कल्पनीयमिति न निर्बन्धः इति भवता इदानीं प्रष्टुं शक्यते। लोके तावत् शरीरादि सहिततया किल व्याप्तिः गृहीता वर्तते घटादिषु, तर्हि तत्रापि एवं कल्प्यताम् इति चेत् तत्र उच्यते शरीरादिकं प्रत्यक्षबाधितमस्ति। घटादिषु दृष्टान्तेषु शरीरम् इन्द्रियाणि अन्ततो गत्वा इन्द्रियाणि सन्ति इति अनुमीयन्ते अनेन इन्द्रियाणि सन्ति इति अनुमीयते। तत्र आत्मनस्संयोगकोऽपि स्वीक्रियते, परन्तु तत्र तु एतत् सर्वम् अस्ति तत्र किं प्रमाणं? कर्ता तु न प्रत्यक्षः, अंकुरादौ महीधरादौ न प्रत्यक्षः। अन्तिमम् एकं वाक्यम् उक्त्वा समापयामि। ज्ञानस्य कर्तृत्व ज्ञान इच्छाकृतीनां कर्तृत्वस्वरूपे प्रवेशो वर्तते, परन्तु तत्र ज्ञानादीनां कारणत्वं तु शरीर इन्द्रिय मनस्संयोगादिजन्यत्व विशिष्टरूपेण कारणत्वम् इति तु कारणताग्रहो नास्ति। कर्तृत्वस्वरूपे इति शब्दः मास्तु, पृथक् कार्यकारणभावः अस्ति। अस्तु, ज्ञानवत्वम् इच्छावत्वं कृतिमत्वं तत्र ज्ञानस्य ज्ञानत्वेनैव रूपेण जनकता तद् इन्द्रिय शरीरादिजन्यत्व विशिष्टरूपेण, यद्यपि तद् विशिष्टरूपेणैव लोके प्रसिद्धं, परन्तु जनकतावच्छेदकरूपेण तद् न निवेश्यते। ज्ञानं अत एव नैयायिकैः किम् उच्यते, उपादानविषयक अपरोक्षज्ञानत्वेनैव कारणत्वम् उच्यते। तत्र किम् उपादानविषयक अपरोक्षज्ञानत्वेनैव ज्ञानस्य कारणत्वम्। ईश्वरस्य अत एव उपादानविषयकज्ञानमेव स्वीक्रियते, अन्यज्ञानम् ईश्वरस्य नास्ति। प्रत्यक्ष अपरोक्षज्ञानमेव स्वीक्रियते, अनुमित्यादिकम् ईश्वरस्य नास्ति। इदम् एकं समाधानम् उक्तं किल, यद् अनुबन्धितया तैः प्रतिबन्धिः काचन कृता अन्तिमवाक्यमेकं वदामि। यदि घटादौ एवं रीतिः अस्ति इति कृत्वा अत्रापि एवं स्वीक्रियताम् इति भवान् वदति चेत्, घटादौ तावत् रूपादिमत्वम् अस्ति इति अन्यत्र वायोपि रूपादिमत्वं कुतः न स्वीक्रियते? सावयवेषु घटादिषु रूपादिमत्वम् अस्ति इति वायोपि स्वीक्रियते इति कश्चन प्रश्नः अन्ते कृतः। परन्तु परन्तु तत्र कार्यकारणभावे विघातं न कुर्मः, परन्तु यदा ज्ञानवत्वेन कारणत्वं वक्तव्यं, तत्र ज्ञाने इन्द्रिय मनस्सन्निकर्षादिजन्यत्व अभावे तस्मिन् पदार्थे ज्ञानत्वमेव न सिद्ध्यति इति पृथक् आपत्तिः स्यात्। सत्यं, ज्ञानत्वं तावत् इन्द्रियादिसन्निकर्षजन्यं, इन्द्रियादिसन्निकर्षत्व व्यापकं वा व्याप्यं वा व्याप्यं इन्द्रियादिसन्निकर्षजन्य अनुमितौ नास्ति। अत एव तत्र तु ज्ञानत्वं प्रति प्रत्यक्ष तत्र सामान्यं तु न स्वीक्रियते। सामान्यं तु चक्षुरिन्द्रिय इन्द्रियजन्य सामान्यज्ञानम् इति नास्ति। भो आत्मनस्संयोगजत्वं तु समीचीनं। ज्ञानत्वम् आत्मनस्संयोगजन्यत्वं व्याप्यं व्यापकं ज्ञानत्वं चेत् ज्ञानत्वम् अस्ति चेत् अवश्यम् आत्मनस्संयोगजन्यत्वं भवति इति तथा नियमः एव अनेन अनुमानेन भज्यते।
तत् कथम् इदानीं सः नियमः स्थितः नहीं सा नियमः नहीं सा नियमः यावत्पर्यन्तम् अंकुरादिविषये भूभूधरादिविषये तत्र ज्ञानम् आत्मनस्संयोगजन्यं वा न वा इति न निश्चीयते तावत्पर्यन्तं न स नियमः न सेत्स्यति एवं भूधरादिकारणीभूतज्ञानम् आत्मनस्संयोगजन्यम् इति स्वीक्रियताम् तदानीं स नियमः स्वीक्रियते ईश्वरस्य सशरीरत्वम् इष्टमेव सिद्ध्यसिद्ध्योः आत्मनस्संयोगजन्यत्वं तत्र सिद्धं च पक्षे यद् साध्यमानं ज्ञानम् आत्मनस्संयोगजन्यम् इति सिद्धं चेत् इष्टापत्तिना शरीरं भगवता इष्यते एव तदेव उच्यते अत्र टीकाकारैः तद् सिद्ध्यनन्तरं वक्तव्यं ज्ञानत्वे इन्द्रियसन्निकर्षो जन्यत्व व्याप्यत्वं नास्ति इति सिद्ध्यनन्तरं वक्तव्यं तत्र पङ्क्तिं पठित्वा वदामि चेत् बहु विलम्बः भवति पङ्क्तिस्तु कदाचित् लभ्यते अत्र बहु विलम्बः भवेत् परन्तु अद्भुतरीत्या तैः टीकाकारैः निर्माण सङ्कल्पान् विधायि इति तत्र अत्र पश्यन्तु ये परमाणून् पुरुषकर्म अधिष्ठितान् जगतः कारणत्वेन मन्यन्ते वा तेन वार्ति टीका कुत्र अस्ति विकल्पानुपत्तेः ईश्वरः बहवः प्रश्नाः ईश्वरः निष्क्रियः अधितिष्ठति वा न वा इति वार्तिके सर्वं पृष्टमस्ति अत्र अस्ति वा कुत्र अस्ति मयापि चतुर्थाध्यायादिकं मया न पठितं तत्र इदं तु किमर्थं दृष्टमिति चेत् तत्र दर्भङ्गा सेमिनार् एकमासीत् किल तदर्थम् अयं भागः मया दृष्टः इदानीं विस्मृतः परन्तु अयं वेदान्तन्यायशास्त्रे चर्चा एव भवति उपाधिः शरीराजन्यत्वम् इत्यादिकं तदेव इदं प्रचलति उपाधिः अवच्छेदकः लोकदृष्ट्या यदि वक्तव्यं तर्हि ईश्वरस्य ज्ञानम् उत्पद्यते इच्छा उत्पद्यते प्रतिष्ठा उत्पद्यते तदर्थं मनः अपि वक्तव्यं शरीरमपि वक्तव्यं भवति तत्रापि पुनः लोकदृष्ट्या तेषामपि शरीरत्वेन जन्यत्वेन अनवस्था स्यात् अतः क्वचित् अस्तु ह्यः रूपवती इति उक्तं किल तत्र संयोगव्यङ्ग्यत्वात् शब्दः नित्यः संयोगव्यङ्ग्यत्वात् रूपवती इत्युक्तं रूपवती इति कथं सङ्गच्छते इति अनन्तरं मया तु एवं चिन्तितं रूपवती इति तु रूपवती इत्येव तत्र भाष्ये अस्ति रूपत्वम् इति शोधनीयमिति आसीत् किल वस्तुतः शब्दो नित्यः इत्यत्र नित्यत्वसाधने तात्पर्यं नास्ति स्थिरत्वसाधने तात्पर्यं क्षणिकत्ववारणे तात्पर्यं तत्र रूपवती इत्युक्तं यतः ह्यः तु रूपत्ववती इति अस्माभिः चिन्तितमासीत् तर्हि तेषु या अनवस्था भवेत् तस्याः वारणं कर्तुम् एकं वा नित्यं शरीरं स्वीकर्तव्यं भवति दोषस्य वारणं तर्हि शरीरं यदि अङ्गीकरोति तदानीमेव तादृशं शरीरं कुत्र उपलब्धमस्ति तर्हि एवं क्रमस्य क्वचित् यदि अवस्थानं कर्तव्यं तर्हि शरीरस्य कल्पनां कृत्वा तस्य नित्यत्वं स्वीकारापेक्षया ज्ञानस्य एव नित्यत्वं
समीचीनं भवति। तर्हि इति इत्यादीनपि परित्यज्य केवलं ज्ञानमेव स्वीक्रियताम्। यावत्पर्यन्तं भवन्तः यावत् समानः तत्र टीकां पठति वा? टीकां पठामि वा? यथा अनित्यशब्दः उत्पत्तिमत्वात् घटवति इति प्रयुक्ते उत्कर्षसमा उच्यते। प्रयुक्ते कश्चित् साध्यदृष्टान्तयोर्धर्मवैचित्र्यात् प्रत्यवतिष्ठेत। साध्यं नाम साध्यवत्। साध्यदृष्टान्तयोः धर्मवैचित्र्यात् प्रत्यवतिष्ठेत। यदि घटसाधर्म्याद् उत्पत्तिमत्वाद् अनित्यशब्दः हन्त तस्मादेव रूपादिमता तेन भवितव्यं। न चेत् अयं घटसाधर्म्येण रूपादिमान् न चेदयं घटसाधर्म्येण रूपादिमान् एवम् अनित्योपि माभूत् इति। एवञ्च प्रत्यवतिष्ठमानः उत्कर्षसमजातिवादी पराजीयते इति अत्र उक्तमस्ति। ततः पूर्वं अत्र पश्यन्तु, मया कृतस्य प्रश्नः अर्थाक्षिप्तस्य विशेषस्य विशेषविरोधः। अर्थाक्षिप्तस्य विशेषस्य शरीरादिमत्वेः प्रमाणविरोधात् विरुद्धता। यथा तृणादिविकारकारित्वात् अग्निमत् हिमम् इत्यत्र विरोधः। वह्निमत्वाक्षिप्त तृणादिविकारोपयुक्त वह्निगत उद्भूत उष्णस्पर्श विरुद्ध शीतस्पर्शस्य प्रत्यक्षेण उपलम्भात् बाधितो विरुद्धो हेतुः। तथा ह्यस्य क्षित्याद्युपादान विषयं ज्ञानम् आत्मनस्सन्निकर्षादि कारणकं न असति तस्मिन् भवतीति तदनेन आक्षिप्तं तच्चात्र प्रमाणबाधितं तन्निवृत्तौ ज्ञानमस्य निवर्तेत। पूर्वपक्ष सर्वोपि उष्णत्व उद्भूति निवृत्तौ इव दाहको वह्निः इति न समाधानम्। अव्यापक निवृत्तौ अव्याप्य निवृत्तेरयोगात्। कारणञ्चेत् अव्यापकं कार्यस्य वक्तुं शक्यते। अव्यापक निवृत्तौ अव्याप्य कथा निवर्तते। हन्त हता तर्हि व्याप्य संगता भवेदेतद् यदि क्षित्याद्युपादानज्ञानमपि अस्य कार्यं स्यात् नित्यन्तु तद् अभ्युपेयते इति न शरीरादिनिवृत्तावपि निवर्तितुम् अर्हति अव्यापकनिवृत्ते अव्याप्यस्य अनिवृत्तेरिति। अन्यथा न अश्ववान् मैत्रः इति गोमानपि न स्यात्। न च बुद्ध्यादीनाम् अनित्यानां बहुलम् उपलब्धेः नित्याबुद्धिरसंभाविनीति साम्प्रतं। न हि प्रत्यक्षाः पाथसीयाः हिमकर्कादयः तद्गताः रूपादयः अनित्या इति तदारम्भकैः परमाणुभिरपि तद्गतैर्वा रूपादिभिर्वा तथा भवितव्यम्। प्रयोगं पश्यन्तु। एतादृशमेव वर्तते अत्र। एवञ्च परिस्थितया प्रमाणबाधः अस्ति। अत्र शरीरसत्त्वे प्रमाणबाधः। एवञ्च इदम् अत्र आचार्यः ईश्वरानुमतिः एकः प्रश्नः लास्ट् अन्तिमप्रश्नः। अत्र प्रमाणबाधः इत्युक्तौ इदम् अनुमानमेव अत्र प्रमाणं वा किञ्चित् अन्यद्वा? प्रमाणबाधः इति पूर्वपक्षी वदति। पूर्वपक्षी विशेषो नाम शरीरसत्त्वे अशरीरकर्तृकत्वं विशेषः अथवा ईश्वरे अशरीरत्वं विशेषः। तस्य प्रमाणबाधः वर्तते। सशरीराणामेव प्रत्यक्ष कर्तृत्वेन प्रत्यक्षतः दृष्टेः इति अर्थः। पूर्वपक्षी तथा वदति। अस्माकं मद्रपुरी संस्कृतमहाविद्यालये प्राक्तनाः प्राचार्याः बहुकालपर्यन्तं प्राचार्याः आसन्। ब्रह्मश्री के बालसुब्रह्मण्यशास्त्रिणः इति। ई बालसुब्रह्मण्यशास्त्रिणामपि गुरवः तैः अहं परीक्षितः इति। मीमांसाकेसरिणः पण्डितराजशास्त्ररत्नाकर इत्यादि बिरुदावलीभूषिताः वैयाकरणाः मीमांसकाः
वेदान्तिनोपि वेदान्तिनः श्रौतप्रयोगं जानन्ति। यतः मया तेषां वाक्यार्थः श्रुतः मम छात्रतादशायां न्यायरक्षामणौ ते वाक्यार्थं कुर्वन्तः आसन् कदाचित् अद्वैतसभायां। तदानीं तैः वेदान्तेपि परिश्रमः कृतः अस्ति इति उच्चैः स्वरेण तेषां वाक्यार्थः अभवत्। तैः सप्तलक्षणीसङ्ग्रहः इति एकः ग्रन्थः रचितः। अयं ग्रन्थः कीदृशः इत्युक्ते अधिकरणरूपेण विवेचनं न करोति, परन्तु प्रत्यधिकरणं यः सिद्धान्तः अस्ति प्रत्यधिकरणम् इत्यपि न, विषयसङ्ग्रहश्च तैः कथं कृतः अस्ति चेत् एकः न्यायः गृहीतश्चेत् तत्सम्बन्धी तद् अपवादो वा अपरः यः न्यायः वर्तते सः अपि एकेन वाक्येन तत्रैव संयोज्यते इति अनया रीत्या सप्तलक्षणीसङ्ग्रहः इति पूर्वमीमांसाग्रन्थः तैः कृतः अस्ति। वदामि, आदिमाः पूर्वमीमांसाशास्त्रस्य 5 अध्यायाः प्रायेण सर्वेषु ग्रन्थेषु स्पृश्यन्ते। अतः तत्रत्याः विषयाः विदिता भवन्ति। न्यायप्रकाशः वा अथवा मीमांसापरिभाषा गृह्यते चेदपि तत्रापि कानि प्रमाणानि भवन्ति, प्रमाणाध्यायविषयः स्पृश्यते, एवं भेदः, अङ्गत्वम्, एतत् सर्वं किञ्चित् किञ्चित् स्पृश्यते। परन्तु अधिकारानन्तरम् अधिकारोपि किञ्चिदेव अस्ति, अधिकाराध्यायानन्तरविषयाः बहवः तत्र शास्त्रान्तरेषु उपयुज्यन्ते, परन्तु तेषां तत्र परिज्ञानं तद्ग्रन्थाध्ययनेन न भवति इति आलोच्य अयं ग्रन्थः शास्त्रीपादैः विरचितः। प्रकरणग्रन्थः इत्यपि न, विषयसूचिकावत् अस्मिन् अधिकरणे इदमस्ति, तदनन्तरम् अयं विचारः, तत्सम्बन्धी अयं विचारः, सर्वे विचाराः सङ्गृहीताः इति न, सर्वे विचाराः प्रधानभूताः विचाराः। एकः न्यायः आगच्छति चेत् इण्डेक्स् ततोपि विलक्षणं तावत् तत्र कदाचित् 2-3 वाक्यान्यपि कुत्रचित् तैः लिख्यते, परन्तु विषयः अतीव उपकारकः भवति इति कृत्वा तेषां ग्रन्थस्य प्रकाशनमपि करणीयम् इति बहुकालात् वीणीनाथन् महोदयानामपि आसीत् इच्छा, परन्तु तैः न कृतं, नाम कर्तुं न शक्तं। तेषां स्वर्गवासानन्तरम् इदं मम हस्ते आगतं, तैरेव मम सकाशे अयं ग्रन्थः दत्तः। मयापि एकस्मिन् सन्दर्भे अस्य किञ्चित् संशोधनं कृत्वा इदं प्रकाशितमस्ति। अस्माकं विद्यालयद्वारा इदं प्रकाशितमस्ति। अतः इदं विद्वद्भ्यः इदानीं दीयते। तत्र यद्यपि प्रारम्भिकस्तरे अस्य उपयोगः इति वक्तुं न शक्यते, यतः विषयपरिज्ञानार्थं प्रागपेक्षा वर्तते शास्त्रपरिचयस्य, परन्तु संक्षिप्ते सन्दर्भे बहवः विषयाः अत्र आगताः सन्ति। एते शास्त्रीपादाः मां भाटरहस्ये परीक्षितवन्तः। तदनन्तरम् एकः प्रश्नः कृतः, आप्तत्वं वेदे कथं भवति, एकः प्रश्नः तैः कृतः। प्रतारणाद्यजन्यहिताहिते इति उच्यते किल, तल्लक्षणम् उक्तं। मया ते तु मां परीक्षितवन्तः तिरुपति विद्यापीठे। आप्तत्वं वेदसाधारणम् आप्तत्वं किं रूपं भाटरहस्ये पृष्टवन्तः। अनन्तरम् अन्यदपि पृष्टं, तत्र प्रथमविभक्त्यर्थविषये सम्बोध्यत्वं नाम किम् इति पृष्टम्। अन्यत्र ते दृष्टः मया व्याकरणे कौमुद्यां परीक्षकाः आसन् शङ्करमठे, काञ्चिमठे कौमुद्यां परीक्षकाः आसन्। अन्यस्मिन् सन्दर्भे एका परीक्षा कृता, एक लघुनिबन्धः लिख्यते चेत् उत्तमसम्भावना 1000 रूप्यकाणि, मध्यमसम्भावना 500 रूप्यकाणि इति। तदानीं तावत् काव्यविषये एते लिखितवन्तः, एतेषां वयः तदानीम् 80, एते लिखितवन्तः।
सुमतांगी वेङ्कटरामशास्त्रिणः आसन्, वेङ्कटरामशास्त्रिणः आसन्, तेपि लिखितवन्तः। तदानीं राधाकृष्णशास्त्रिणः एव तत्र निर्वाहकः। तैः उक्तम् अस्माभिस्तावत् यूनां कृते इयं परीक्षा स्थापिता, एते निबन्धं लिखन्ति चेत् वयं किं कुर्मः। वस्तुतः 80 प्रायः 80 वयस्कः ते, तेषां विषये बहु श्रुतमस्ति। यत् ES वरदाचार्याः आसन् किल, तेषामपि गुरवः ते अत्रैव पठितवन्तः। ES वरदाचार्याः अत्रैव अधीतवन्तः मीमांसाशास्त्रम्।